श्रीगुरुभ्यो नमः। हरिः ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं एकाररूपायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 5 अध्यायं 4 सुख दुःख विमर्शनम्। ओं नमः चण्डिकायै। व्यासोवाच गते धूते सुरेन्द्रोऽपि समाहूय सुरानत यमवायुधनाध्यक्ष वरुणानिदमूचिवान् महिषो नाम दैत्येन्द्रो रम्भपुत्रो महाबलः वरदर्पमदोन्मत्तो माया शतविचक्षणः तस्य धूतेद्य सम्प्राप्तः प्रेषितस्तेन भूसुराः स्वर्गकामेन लुब्धेन मामुवाचेदृशं वचः त्यजद्देवालयं शक्रयते चं व्रजवासव सेवां वा कुरु दैत्यस्य महिषस्य महात्मनः। दयावान् दानवेन्द्रोऽसौ सते वृत्तिं विधास्यति न तेषु प्रत्यभूतेषु न कुप्यति कदाचन नो चेद्युद्धाय देवेशे सेनोद्योगं कुरु स्वयं गते मयि स दैत्येन्द्रः त्वरितं समुपेष्यति इत्युक्त्वा स गतो दूतो दानवस्य दुरात्मनः किं कर्तव्यं मतः कार्यं चिन्तयद्वं सुरोत्तमाः दुर्बलोऽपि न चोपेक्षः शत्रुर्बलवतासुराः विशेषेण सदोद्योगी बलवान् फलतर्पितः उद्यमः किल कर्तव्यो यथा बुद्धि यथा फलं दैवादीनो भवेन्नूनं जयो वात पराजयः। यानमप्यधुना नैव कर्तव्यं सहसा पुनः प्रेक्षका प्रेषणीयाश्च शीघ्रगा सुप्रवेशका इङ्गितज्ञाश्च निस्सङ्गा निःस्पृहा नसत्यवादिनः सेनापि योगं प्रस्थानं फलसङ्ख्यां यथार्थतः वीराणां च परिज्ञानं कृत्वा यान्तु त्वरान्विताः ज्ञात्वा दैत्यपदे तस्य सैन्यस्य च फलाफलं करिष्यामि ततस्तूर्णं यानं वा दुर्गसङ्ग्रहं विचार्य खलु कर्तव्यं कार्यं बुद्धिमता सदा सहसा विहितं कार्यं दुःखदं सर्वथा भवेत् तस्माद् विजृम्य विमृश्य कर्तव्यं सुखदं सर्वथा बुधैः नात्र भेद विधेया विधिवत्तज्ञः तेषु कार्यपरेषु च अन्यथा विहितं कार्यं विपरीतफलप्रदम् सर्वथा तद्भवेन्नानमज्ञातमौषधं यथा व्यासोवाच इति सञ्चिन्त्य तैः सर्वैः प्रणीतिं कार्यवेदनं प्रेषयामास देवेन्द्रः परिज्ञानाय पार्थिवदूतस्तु त्वरितो गत्वा समागम्य सुराधिपं निवेदयामास तदा सर्वसैन्यफलाफलं ज्ञात्वा तद्बलमुद्योगं दुराषाढति विस्मितः देवाचोदयत्तूर्णं समाहूय पुरोहितं मन्त्रविदां श्रेष्ठं चकार त्रिदशेश्वरः उवाचाङ्गिरस श्रेष्ठं सर्वज्ञोऽसि समुत्पन्ने कार्ये त्वं कतिरत्यनः दानवो महिषो नाम महावीर्यो मदान्वितः योद्धुःखमसमायाति बहुभिर्दानवैर्वृतः तत्र प्रतिक्रियाकार्या त्वया मन्त्रविधातूनां तेषां शुक्रस्तथा त्वं मे विघ्नहर्तासु संयतः व्यासोवाच तच्छ्रुत्वा वचनं प्राह दुरासाहं बृहस्पतिः विचिन्त्य मनसा कामं कार्यसाधनतत्परः गुरुर्वाच स्वस्थो भव सुरेन्द्र त्वं धैर्यमालम्ब्य मारिष व्यसने च समुत्पन्ने न त्याज्यं धैर्यमाशु वै जया जयो सुराध्यक्ष दैवादीनो सदैव हि स्थातव्यं धैर्यमालम्ब्य तस्मात् उद्यमः सर्वथा कार्यो यथा पौरुषमात्मनः मुनयोऽपि हि मुक्त्यर्थम् उद्यमैकरता सदा दैवादीनं च जानन्तो योगध्यानपरायणाः तस्मात् सदैव कर्तव्यो व्यवहारोति दोत्य
सत्यमः सुखं भवतु वा मा वा दैवे का परिदेवना विना पुरुषकारेण कदाचित् सिद्धिमाप्नुयात् अन्तवत् पङ्गुवत् कामं न तदा मुदमावहेत् कृते पुरुषकारेऽपि यदि सिद्धिर्न जायते न तत्र दूषणं तस्य दैवादीने शरीरिणि कार्यसिद्धिर्न सैन्येऽस्ति न मन्त्रे न च मन्त्रणे न रते न बुद्धिमान् क्षुधितक्षेते निर्बुद्धिर्भोगवान् भवेत् कातरो जयमाप्नोति शूरो याति पराजयं दैवादीने तु संसारे कामं का परिदेवना उद्यमे योजयेन्नूनं भवितव्यं सुराधिप दुःखदे सुखदे वापि तत्र तौ न विचिन्तयेत् दुःखे दुःखादिकान् पश्येत् सुखे पश्येत् सुखादिकम् आत्मानं हर्षशोकाभ्यां शत्रुभ्यामिव नार्पयेत् धैर्यमेवावकन्तव्यं हर्षशोकोद्भवे बुधैः आधर्याद्यादृशं दुःखं न तु धैर्येऽस्ति तादृशं दुर्लभं सहनत्वं वै समये सुखदुःखयोः हर्षशोकोद्भव चतुर्विंशतिरिक्तोऽस्मि किं मे दुःखं सुखं च किं प्राणस्य क्षुत्पिपासे त्वे मनसः शोकमूर्च्छने जरामृत्युशरीरस्य षडूर्मिरहितः शिवः शोकमोहौ शरीरस्य गुणौ किं मे अत्र चिन्तने शरीरं न अहमथवा तत् सम्बन्धी न चाप्यहं सप्तैक षोडशादिभ्यो विभिन्नोऽहं सदा सुखी प्रकृतिर्विकृतिर्नाहं किं मे दुःखं सदा पुनः इति मद्वासुरेशत्वं मनसा भव निर्ममः उपायप्रथमोऽयं ते दुःखनाशेषतः कृतो ममता परमं दुःखं निर्ममत्वं स्वपरं सुखं सन्तोष ततो विवेककर्तव्यो भवितव्यो सुराधिप प्रारब्धकर्मणां नाशो न भोगाल्लक्ष्यते किल यद्भवी तद्भवत्येव का चिन्ता सुखदुःखयोः सुरैः सर्वैः सहायैव बुद्ध्या वा तव सत्तम सुखं क्षयाय पुण्यस्य दुःखं पापस्य मारिष तस्मात् सुखक्षये हर्षः कर्तव्यः सर्वथा बुधैः अथवा मन्त्रयित्वाद्य गुरुयत्नं यथा विधि कृते यत्ने महाराज भवितव्यं भविष्यति इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे भयातुरेन्द्रादिदेवैः सुरगुरुणा सह परामर्शवर्णनं नाम चतुर्थोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।